श्रीमद्भागवतं षष्ठस्कन्धः अध प्रथमोऽध्यायः 38 श्लोकम् विष्णुदूतावूचुको यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूत धर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं कथं स्वीक्रियते दण्ड किं वा स्थानमींशितं दण्ड्या किं कारिणः सर्वे आकोष्विक्तकदीचिनृणां यमदूतावूचुको वेद प्रणिकितो धर्मो ह्यधर्मस्तद्विपर्ययः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रुम येन स्वतां यमी भावा रजः सत्त्वतमो मयाः गुणनाम क्रियारूपैर्विभाव्यन्ते यदा ततम् सूर्यो अग्निकं मरुद्गाव सोमसन्ध्यागनीदिशक कंकु कालो धर्म इति एतैदैक्यश्च साक्षिणः एतै अधर्मो विज्ञात स्थानं दण्डश्च युज्यते सर्वे कर्मानुरोधेन दण्डमर्गन्धिकारिणः सम्भवन्ति हि भद्राणि विपरीतानि चाणकाः कारिणां गुणशङ्कुस्ति देहवानाय कर्मकृत् येन यावान् यदा धर्मो वेगसमीहितः स एव तद्बलं भुङ्क्ते तथा धावदमुत्र वै यदेकदेव प्रवाहः त्रैविध्यम् उपलभ्यते भूतेषु गुणवैचित्र्यार्थानि यत्रानुमीयते वर्तमानो अन्ययो कालो गुणाभिज्ञापको यथा एवं जन्मान्ययोरेतत् धर्माधर्म निदर्शनं मनसैव पुरे देव पूर्वरूपं विपश्यति अनुमींशाब्दे पूर्वं मनसा भगवान् जग यदाज्ञस्तमसा विक्त उपास्ते व्यक्तमेव हि न वेद पूर्वम् अपरं नष्टजन्म स्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदाद पञ्चभिः एकस्तु षोडशेन त्रीन् स्वयं शब्ददशो श्रुते तदेतत् षोडशकलं लिङ्गं शक्तित्रयं मगत् तत्ते अनुशंसृत्यं पुंसे कर्षोऽसोगपयार्दिता देहज्ञोजित षष्ट्वर्गो नेचन् कर्माणि कार्यते कोशकार इवात्मानं कर्मणा आचार्य मुख्यते न हि कच्चक्षणमपि जादोदिष्टत्य कर्मकृत् कार्यते हवसः गुणैः स्वाभाविकैर्बलात् लब्धा निमित्तम् अव्यक्तं व्यक्ताव्यक्तं भवद्युत यदा योनि यदा बीजं स्वभावेन बलीयसा एष प्रकृतिसङ्केन पुरुषस्य विपर्ययः आश्रित्य एव न चिराति शङ्कात् विलीयते अयं कीसुतसम्पन्न शीलवृद्धगुणालयः ऋतवृतो मरुद्धान्तकः सत्यवान् मन्त्रविच्युचिः कुर्वग्नि यदीति वृद्धानां शुश्रूषो निरहङ्कृतः सर्वबोधसुकृत्साधोर्मितवागनशूयकः एकदाशो वनं जात पितृसन्देशकृत्विजः आदाय तत आवृद्य फलपुष्पशमित्कुशान् ततश्च कामिनं कञ्चे चोत्रं शकभुजिश्चया भीत्वा च मधुमैरेयं मदाकूनितनेत्रया मद्दया विश्लधन्नीव्या व्यपेदं निरभद्रवम् क्रीडन्तमनुगायन्तम् हसन्तमयनयान्तिके दृष्ट्वा तां कामलिब्धेन बाहुना परिरम्बिता जगामकृच्छयवशं सकशैव विमोहितः स्तम्भयन्नात्मना आत्मानं यावत् सत्त्वं यदा सुतं न शशाकसमादातुं मनोमदनवेबितं तन्निमित्त स्मर व्याजग्रह क्रस्तो विचेतनः तामेव मनसा ध्यायन् सधर्मात् विररामः तामेव दोषयामास विद्रेयेनातेन यावता ग्राम्यैर्मनोरमै कामे प्रशीतेत यदा तदा विभ्रं स्वभार्यं अभ्रौढं कुले मगधिलम्बिता विषस्सर्जा सिरात्पाप स्वैरिण्या भाङ्गविद्दति यतस्ततश्चोभनिन्ये न्यायते अन्यायतो धनम् भाभाराशा कुटुम्बिन्या कुटुम्बं मन्दधीरयं यदशौ शास्त्रमुल्लङ्घ्य स्वरैचार्याय गर्ग्यतः अवर्तत चिरं काल महायुरशर्मिलात् ततयेन दण्डपाने सकाशं कृतकल्पिषं देश्यो मोकृतिर्वेषं यत्र दण्डेन शुध्यति इति श्रीमद्भागवतमहापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिल उपाख्येन प्रथमोऽध्यायः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द सद्गुरुनाथ महाराज की जय।